शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ शान्ति शान्ति शान्तिः ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ गणानां त्वा गणपतिगं मवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतान् शृण्वन्नूतिभिः सीदसाधनम् ॐ श्रीमहागणपतये नमः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु वाग्देव्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ ॐ शान्ति शान्ति शान्तिः देवी कवचम् ॐ अस्य श्रीचण्डी कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातुरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गजपे विनियोगः ॐ नमश्चण्डिकायै ॐ मार्कण्डेय उवाच ॐ यद्गुह्यं परमल्लोके सर्वरक्षाकरणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामहः ब्रह्मोवाच अस्ति गुह्यतमौ विप्र सर्वभूतोपकारकम् देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापदन्तस्य पश्यामि शोकदुःखभयन्नहि यैस्तु भक्त्या स्मृता नूनं तेषां सिद्धिप्रजायते प्रेतसंस्तातु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता
नाना भरण शोभाढ्या नाना रत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधम् ठेटकन्दोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च शाङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्त्यायुधानि तन्देवानां च हिताय वै महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेवतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां रक्षकौबेरी ईशन्याम् ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेदधस्तात् वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शववाहना जया मे अग्रतस्तास्तु विजयास्तास्तु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखां मे द्योतिनी रक्षे दुमामूर्धनी विवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेत् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्किनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये च चण्डिका घण्टिकाञ्चित्रघण्टा च महामाया च तालुके कामाक्षी च बुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंसे धनुर्धरी नीलग्रीवा बहिःकण्ठे नलिकान्नलकूबरी खड्गधारिण्युभौ स्कन्धौ बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीस्तथा नखाञ्चूलेश्वरी रक्षेत् कुक्षौ रक्षेन्नलेश्वरी स्तनौ रक्षेन्महालक्ष्मीर्मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी भूतनाथा च मेढ्रं मे ऊरु महिषवाहिनी जङ्घे महाबला प्रोक्ता सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादौ चामित तेजसे पादाङ्गुलीश्चैर्मे रक्षेत् पादाधस्तलवासिनी नखान्तंष्ट्राकराणि च केशां चैवोद्वकेशिनी रोमकूपेषु कौबेरी त्वचौ वागीश्वरी तथा रक्तमज्जावसामांसान्यस्ति मेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्ज्वाला अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षे छायाञ्चत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणापानौ तथा व्यानं समानोदानमेव च यशकीर्तिं च लक्ष्मीं च सदा रक्षतु वैष्णवी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षेत् विजया सर्वतस्थिता
Rakshahinam tu yatsthanam varjitam kavachenatu. Tatsarvam rakshame devi jayanti papanashini. Padame kanna gacchetu yadichechubamatmana. Kavachenavuto nitya yatra yatradhi gacchati. Tatra tattarthalabhascha vijayasarvakamikaha. Yayam kamayate kaman tantam prapnoti nishchitam. Paramaishvarya matulam prapsyate bhutale pumana. Nirbhayo jayate martya sangrameshva parajita. Trailokye tu bhavet pujya kavachenavruta pumana. Idam tu devya kavacham devanamapi durlabham. Yah patet prayato nityan trisandhyam shraddhayanvita. Daivi kala bhavet tasya trailokyeshva parajita. Jivet varshatam sagramam apamrutyu vivarjita. Nashyanti vyadhaya sarve luta visphotakadaya. Stavaram jangamau vapi kruttiman chapi advrisham. Abhicharani sarvani mantra yantrani bhutale. Bhucharah kecharashchaiva jalajashchopadeshika. Sahajah kulajamalash shakini dakini tatha. Antarikshachara ghora dakinyascha mahabala. Grahabhuta pishachashcha yaksha gandharva rakshasa. Brahma rakshasa vetala. Ushman dabhairavadaya nashyanti darshanat tasya kavache hrudi samstite manonnatir bhavet rajnas tejo vruddhikaram param yashasa vardhate sopi kirti mandita bhutale japet saptashatim chandim krutvatu kavacham pura yavad bhumandalam datte sashailavana kanakam Tavat tishtati medinyam santati putra pautriki Dehante paramam sthanam yatsurairapi durlabham Prapnoti purusho nityam mahamaya prasadata Om Shri Jagadamba arpanamastu Om Shanti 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 Ata Argastotram Om Asya Shri Argala Stotra Mantrasya Vishnu Rishi Anushtup Chandaha Shri Mahalakshmi Devata Shri Jagadambat Pritaye Saptasati Patanga Chape Vinyogaha Om Namaschandikaye Om Markandeya Vacha Om Shayanti Margalakari Patrakari Kaparini Durga Shumasivata Trishvata Shvata Namostute Madhukaita Bhavitra Vivita Trivarade Namaha Rupam Dehi Jayam Dehi Yasho Dehi Visho Jahi Mahishasura Nirnashavita Trivarade Namaha Rupam dehi jayam dehi yasho dehi dvijo jahi Vanditiam kriyuge devi sarvasaubhakyadayini Rupam dehi jayam dehi yasho dehi dvijo jahi Rakta bija vade devi janda munda vinashini Rupam dehi jayam dehi yasho dehi dvijo jahi Achintya rupa charite sarva shatru vinashini Rupam dehi jayam dehi yasho dehi tvijo jahi Nate pya sarvada bhaktya jambike turita hahe Rupam dehi jayam dehi yasho dehi tvijo jahi Stuvapyo bhakti porvam tvam jambike vyatinashini Rupam dehi jayam dehi yasho dehi tvijo jahi Chandike satatanye tvam rajayanti hapaktitaha Rupam dehi jayam dehi yasho dehi tvijo jahi
Dehi saubhagyam arogyam dehi dehi param sukham. Rupam dehi jayam dehi yasho dehi tvisho jahi. Vitehi tishishtam nasham vitehi paramuchakaihi. Rupam dehi jayam dehi yasho dehi tvisho jahi. Vitehi tishikayanam vitehi paramam shriyam. Rupam dehi jayam dehi yasho dehi tvisho jahi. Vidyavantalya jasvantallakshmin vantan chanam kuru. Rupam dehi jayam dehi yasho dehi tvisho jahi. Prajam tadaitya tarpangi jandike pranatayame. Rupam dehi jayam dehi yasho dehi tvisho jahi. Chaturbhuje chaturvaktra samstute parameshvari. Rupam dehi jayam dehi yasho dehi tvisho jahi. Krishnena samstute devi shashvapaktya tvamambike. Rupam dehi jayam dehi yasho dehi tvisho jahi. Himachola sutanata samstute parameshvari. Rupam dehi jayam dehi yasho dehi tvisho jahi. Sura sura shiro ratnani krushta charanibike. Rupam dehi jayam dehi yasho dehi tvisho jahi. Indrani patti sampava puchite parameshvari. Rupam dehi jayam dehi yasho dehi tvisho jahi. Devi bhakta chano dama tattanam dottayembike. Rupam dehi jayam dehi yasho dehi tvisho jahi. Putram dehi tanam dehi sarvakamascha dehi me. Rupam dehi jayam dehi yasho dehi tvisho jahi. Patnim naromanam dehi manovrittanusarini. Tarinin durga samsara sagarasya kulotpavam. Idam stotram pavitvam tu mahastotram pate naraha. Sattu saptashatim sankhya varam apnoti sampadam. Om Shri Jagadamba Panamastu. Atha kilaka stotram. Om Asya Shri Kilaka Mantrasya Shivarishihi Anushtup Chandaha Shri Mahasaraswati Devata Shri Jagadamba Prityartham Saptashati Pathanga Jape Viniyogaha Om Namah Chandikayai Om Markandeya Uvacha Om Vishuddha Jnana Dehaya Trivedi Divya Chakshushe Shreyah Prapti Nimittaya Namah Somadhadharine Sarvamedat Vinayastu Mantranam Apikilakam Sopikshema Mavapnoti Satatanjapya Tatparaham Siddhyanyuchatanadini Vastuni Sakalanyapi Yetenastu Vatan Nityam Stotra Matrena Siddhyati Namantro Naushadhan Tatra Nakinchita Vivityate Vina Japyena Siddhyeta Sarvamuchatanadikam Samagranyapi Siddhyanti Loka Shankami Mam Haraha Kritvani Mantra Yamasa Sarvameva Midam Shubham Stotrao Vaichandikayastu Tachya Guhyanchakarasaha Samaptirna Chapunyasya Thaya Thavanniyantranam Sopikshema Mavapnoti Sarvameva Nasamshayaha Krishna yamva chaturdashya mashtam yamva samahitah tadadiprati grinhati nanya thaisha prasidati ittham rupena keelena mahadevena keelitam yonishkeelam vidhayaina nityan japati susphutam sasiddha saganasopi gandharvo jayate vane na chaivapyata tastasya bhayam kvapi hi jayate Napa mrityu vashayati mrito mokshama vapnuyat
ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्ये यत्प्रसादेन सौभाग्यारोग्यसम्पतः शत्रुहानुः परो मोक्षस्तूयते सा न किञ्जनैः ॐ श्रीजगदम्बार्पणमस्तु ॐ अस्य श्रीनवाक्षरी महामन्त्रस्य मार्कण्डेय ऋषिः जगति छन्दः श्रीचण्डिका परमेश्वरी देवता ऐं बीजं ह्रीं शक्तिः क्लीं कीलकं श्रीचण्डिका परमेश्वरी महामन्त्रप्रसादसिद्ध्यर्थे जपे विनियोगः ह्रां अङ्गुष्ठाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठिकाभ्यां नमः ह्रः करतलकरपृष्ठाभ्यां नमः ह्रां हृदयाय नमः ह्रीं शिरसे स्वाहा ह्रूं शिखायै वषट् ह्रैं कवचाय हुं ह्रौं नेत्रत्रयाय वोषट् ह्रः अस्त्राय फट् भूर्भुवस्रोमिति दिग्बन्धः ध्यानम् मातर्मे मधुकैटभग्निमहिषाप्राणापहारोद्यमे हेलानिर्मितधूम्रलोचनवधेहे चण्डमुण्डार्दिनी निःशेषीकृतरक्तबीजदनुजे नित्येनि शुम्भापहे शुम्भध्वंसिनि संहराशु दुरितं दुर्गे नमस्तेऽम्बिके लं पृथिव्यात्मने गन्धं कल्पयामि हं आकाशात्मने पुष्पं कल्पयामि यं वायुवात्मने धूपं कल्पयामि रं अग्न्यात्मने दीपं कल्पयामि वं अमृतात्मने अमृतं कल्पयामि सं सर्वात्मने समस्तोपचारान् समर्पयामि अं ऐं ह्रीं क्लीं चामुण्डायै विच्छे आं ऐं ह्रीं क्लीं चामुण्डायै विच्छे इं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ईं ऐं ह्रीं क्लीं चामुण्डायै विच्छे उं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ऊं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ऋं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ॠं ऐं ह्रीं क्लीं चामुण्डायै विच्छे लुं ऐं ह्रीं क्लीं चामुण्डायै विच्छे लुं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ऐं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ऐं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे औं ऐं ह्रीं क्लीं चामुण्डायै विच्छे अं ऐं ह्रीं क्लीं चामुण्डायै विच्छे अह ऐं ह्रीं क्लीं चामुण्डायै विच्छे कं ऐं ह्रीं क्लीं चामुण्डायै विच्छे खं ऐं ह्रीं क्लीं चामुण्डायै विच्छे गं ऐं ह्रीं क्लीं चामुण्डायै विच्छे घं ऐं ह्रीं क्लीं चामुण्डायै विच्छे नं ऐं ह्रीं क्लीं चामुण्डायै विच्छे चं ऐं ह्रीं क्लीं चामुण्डायै विच्छे छं ऐं ह्रीं क्लीं चामुण्डायै विच्छे जं ऐं ह्रीं क्लीं चामुण्डायै विच्छे झं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ण्यं ऐं ह्रीं क्लीं चामुण्डायै विच्छे तं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ठं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ढं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ढं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ण्यं ऐं ह्रीं क्लीं चामुण्डायै विच्छे तं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ठं ऐं ह्रीं क्लीं चामुण्डायै विच्छे दं ऐं ह्रीं क्लीं चामुण्डायै विच्छे धं ऐं ह्रीं क्लीं चामुण्डायै विच्छे नं ऐं ह्रीं क्लीं चामुण्डायै विच्छे पं ऐं ह्रीं क्लीं चामुण्डायै विच्छे फं ऐं ह्रीं क्लीं चामुण्डायै विच्छे बं ऐं ह्रीं क्लीं चामुण्डायै विच्छे भं ऐं ह्रीं क्लीं चामुण्डायै विच्छे मं ऐं ह्रीं क्लीं चामुण्डायै विच्छे यं ऐं ह्रीं क्लीं चामुण्डायै विच्छे रं ऐं ह्रीं क्लीं चामुण्डायै विच्छे लं ऐं ह्रीं क्लीं चामुण्डायै विच्छे वं ऐं ह्रीं क्लीं चामुण्डायै विच्छे शं ऐं ह्रीं क्लीं चामुण्डायै विच्छे षं ऐं ह्रीं क्लीं चामुण्डायै विच्छे सं ऐं ह्रीं क्लीं चामुण्डायै विच्छे हं ऐं ह्रीं क्लीं चामुण्डायै विच्छे ळं ऐं ह्रीं क्लीं चामुण्डायै विच्छे क्षं ऐं ह्रीं क्लीं चामुण्डायै विच्छे क्षं ऐं ह्रीं क्लीं चामुण्डायै विच्छे लं ऐं ह्रीं क्लीं चामुण्डायै विच्छे हं ऐं ह्रीं क्लीं चामुण्डायै विच्छे सं ऐं ह्रीं क्लीं चामुण्डायै विच्छे षं ऐं ह्रीं क्लीं चामुण्डायै विच्छे शं ऐं ह्रीं क्लीं चामुण्डायै विच्छे वं ऐं ह्रीं क्लीं चामुण्डायै विच्छे
లం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, రం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, యం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, మం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, భం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, బం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, హం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, పం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, నం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ధం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, దం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, థం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, తం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, నం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ధం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, డం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, థం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, టం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ణ్యం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఝం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, జం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఛం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, చం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, నం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఘం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, గం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఖం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, కం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, అహ ఐం హ్రీం క్లీం చాముండాయ విచ్చే, అం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఔం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఓం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఐం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఏం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, లూం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, లుం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, రూం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, రుం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఊం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఉం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఈం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఇం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, ఆం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, అం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, అం ఆం ఇం ఈం ఉం ఊం రుం రోం లుం లోం ఏం ఐం ఓం ఔం అం అహ ఐం హ్రీం క్లీం చాముండాయ విచ్చే, కంఖం గం ఘణం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, చంఛం ఝం ఝణ్యం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, టంఠం ఢం ఢం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, తంథం ధం ధన్నం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, పం ఫం భం భం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, యం రం లంబం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, షం షం సం హం లం క్షం ఐం హ్రీం క్లీం చాముండాయ విచ్చే, హ్రాం హృదయాయ నమః, హ్రీం శిరసే స్వాహ, రూం శిఖాయై వషట్, హ్రైం కవచాయ హుం, రౌం నేత్రత్రయాయ వౌషట్, హ్రః అస్త్రాయ పట, భూర్భువస్రోమితి దిగ్విమోకః. ధ్యానం. మాతర్మే మధుకైటభగ్నిమహిషా ప్రాణాపహారోద్యమే హేళా నిర్మిత ధూమ్రలోచన వధేహ చండముండార్దిని నిశ్వేషీకృతరక్తబీజదనుజే నిత్యే నిశుంభాపహే శుంభధ్వంసిని సంహరాశుదురితం దుర్గే నమస్తేంబికే. లం పృథివ్యాత్మనే గంధం కల్పయామి, హం ఆకాశాత్మనే పుష్పం కల్పయామి, యం వాయువాత్మనే దీపం ధూపం కల్పయామి, రం అగ్నియాత్మనే దీపం కల్పయామి, వం అమృతాత్మనే అమృతం కల్పయామి, సం సర్వాత్మనే సమస్తోపచారాన్ సమర్పయామి. వేదోక్త రాత్రి సూక్తం ఓం అస్య శ్రీరాత్రీతి సూక్తస్య కుశిక ఋషిః రాత్రిర్దేవతా గాయత్రీ ఛందః శ్రీజగదంబా ప్రీత్యర్థే సప్తశతీ పాఠాదౌ జపే వినియోగః. ఓం రాత్రీ వ్యక్షదాయతి పూరుత్రా దేవ్యా అక్షభీః విశ్వా అధిశ్రియోధిత ఓర్వప్రా అమర్త్యా నివతో దేవ్యో ఉద్వతాః జ్యోతిషా భాసతే తమః నిరుస్వసారమస్కృతోషసన్ దేవ్యా ఆయతి అపేదూహాసతే తమః సానో అద్యయశ్యా వయన్నితేయమన్న విష్మహి వృక్షేణ వాసతిం వయః నిగ్రామాసో అవిక్షత నిపద్వంతో నిపక్షిణః నిశ్శేనాశ్చిదత్తినః యావయా
ब्रह्म्याम् औरकै यवयस्तेन मोर्म्ये अथा न सुतरा भवा उपामापेपी शत्तमः कृष्णौ व्यक्तमस्तिता उषा ऋणेव यातया उपातेगा इवाकारौ वृणीष्वधूहितर्थिवः रात्रिस्तो मन्न जिज्ञुषे ॐ शान्ति शान्ति शान्तिः अथ प्रथमोऽध्यायः विनियोगः ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थं कर्मार्थे जपे विनियोगः ध्यान ॐ कङ्कच्चक्रकदेषु चापपरिकां शूलम्बुशुन्दीं शिरः शङ्कं सन्ददतीं करायस्त्रेणां सर्वाङ्गपूषामृतां नीलश्मत्युसिमास्य पादतशकां सेवे महाकालिकां यामस्तौ स्वपिते खरौ कमलजो हन्तुं मथुं कैतभम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्ण्यः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामयतदुत्पत्त्यु विस्तरात् कदतो मम महामायानुभावेन यथा मन्वन्तराखिपः तपभूव महापागस्तावर्ण्यस्तनयोरवेः स्वरोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोला विद्वंसिनस्तदा तस्य तैरभवत्युद्घमतिप्रबलदन्दिनः न्यूनैरपि सतार्युद्धे कोला विद्वंसिभिर्जितः ततः स्वपुरमायातो निज देशाधिपोऽभवते आक्रान्त महाभागस्तायस्तदा प्रबलारिभिः आमात्यैर्बलिभिर्तुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलञ्चापहृतं तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतस्त्वां यस्त भूपतिः एकाकीकयमारुह्य जगामगहनो वनम् सतत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कञ्चित् सकालञ्च मुनिना तेन सत्कृतः इतश्चेतश्च विचरं तस्मिन् मुनिवराश्रमे सोऽचिन्तयत्तदा तत्र ममत्वाकृष्टमानसः मत्पूर्वाः पालितं पूर्वं मया हीनं पुरं हितते मत्प्रीत्यैस्तैरसत्प्रीत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरो हस्ति सदा मदः मम वैरिव शय्यातः कान् ते ये ममानुगता नित्यं प्रसादघनभोजनैः अनुवृत्तिं ध्रुवन्तेत्य कुर्वन्त्यन्यमहीभृताम् असंव्यक्ययशीलायस्तायः कुर्वद्भिस्ततौ व्ययम् सञ्चितस्तोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः सपृष्टस्तेन कश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच स तौ वैश्य प्रश्रयान्वनतो नृपम् समाधिर्नाम वैश्योऽहमुत्पन्नोऽथ निनाङ्कुले
पुत्रधारैर्निरस्तश्चधनलोभादसात्कुकिः विहीनश्चधनार्तारायः पुत्रैरादाय मे धनं वनमप्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेत्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दार संस्थितः किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतं कथं ते किन्नु सत्प्रित्ता दुर्वृत्ताः किन्नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धाः पुत्रदाराधिभिर्घनैः तेषु किं भवतः स्नेहमनुपध्नाति मानसं वैश्य उवाच एवमेतत्यथा प्राह भवानस्मत्कतौ वचः किं करोमि न पध्नाति मम निष्ठुरतां मनः यैस्तन्त्यच्यपि त्रिस्नेहं धनलुब्धाैर्निराकृतः पतिस्वजनकार्तं च कार्तितेष्वेव मे मनः किमेतन्नापि जानामि जानन् नपि महामते यत्प्रेम प्रवणं चित्तौ विगुणेष्वपि पन्थुषु तेषां कृते मे निःश्वासादौर्मनस्यञ्च जायते करोमि कियन्न मनस्तेष्वप्रीतिषु निष्ठुरं मार्कन्देय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वाश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु तौ यथान्यायै यथार्थं तेन संविदम् उपविष्टौ कथाः कश्चिच्चक्रतुर्वाश्य पार्थिवौ राजोवाच भगवं त्वामहं प्रष्टुमिच्छाम्येकौ वदस्व तते दुःखाय यन्मे मनसस्वचित्ताय ततौ विना मम त्वं गतराजस्य राजाङ्गेष्व किलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रायैर्दाराय प्रीत्यायस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु कार्ती तथाप्यति एवमेष तथाहं च द्वावप्यत्यं ह्यदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोको ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान् कस्य ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागयान्ति चैवं पृथक् पृथके दिवान्धाः प्राणिनः केचित्रात्रावन्धास्तथा परे केचित्तिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजास्तत्यं किन्नु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणाय यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छवचंच्छुषु कनमोक्षादृतान्मोखात् पीत्यमानानपि क्षुधा मानुषा मनुचव्याग्रसाखिलाशास्तुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामायां प्रभावेन संस्तारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगते ज्ञानिनामपि चेदांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगते तच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये
విద్యా పరమా ముక్తేర్ హేతు భూతా సనాతనీ సంసార పంథ హేతుశ్చ సైవ సర్వేశ్వరేశ్వరీ రాజోవాచ భగవన్ కాహి సా దేవీ మహామాయేతి యాం భవాన్ ప్రవీతి కథముత్పన్నా సా కర్మాస్యాశ్చ కిం త్విచ యత్ప్రభావాచ సా దేవీ యత్వరూపాయ తత్సర్వం శ్రోతుమిచ్ఛామి త్వత్తో బ్రహ్మవిదౌ వరా ఋషిరూపా నిత్యైవ సా జగన్మూర్తిస్తయా సర్వమిదం తతం తథాపి తత్సముత్పత్తిర్బహుధా శ్రూయతాం మమ దేవానాం కార్యసిద్ధ్యర్థమావిర్భవతి సా యదా ఉత్పన్నేతి తదా లోకే సానిత్యాప్యభిధీయతే యోగనిద్రై యదా విష్ణుర్జగత్యేకార్ణవీకృతే ఆస్తీర్యశేషమభజత్ కల్పాంతే భగవాన్ ప్రభుః తదా ద్వావసురౌ ఘోరౌ విఖ్యాతౌ మధుకైతభౌ విష్ణుకర్ణ్యమలోద్భూతౌ హంతుం బ్రహ్మానముద్యతౌ తనాభికమలే విష్ణో స్థితో బ్రహ్మా ప్రజాపతిః దృష్ట్వా తావసురౌ చోగ్రౌ ప్రసుప్తం చ జనార్దనం తుష్టావయోగ నిద్రాంతామేకాగ్రహృదయస్థితః విబోధనార్థాయ హరేర్హరినేత్రకృతాలయాం విశ్వేశ్వరీం జగద్గాత్రీం స్థితి సంహారకారిణీం నిద్రాం భగవతీ విష్ణోరతులాం తేజసః ప్రభుః బ్రహ్మోవాచ త్వం స్వాహా త్వం స్వధా త్వం హి వషత్కారస్వరాత్మికా శుద్ధా త్వమక్షరే నిత్యే త్రిధా మాత్రాత్మికా స్థితా అర్థమాత్రా స్థితా నిత్యాయానుచార్యా విశేషతః త్వమేవ సంత్యా సావిత్రీ త్వం దేవి జననీ పరా త్వయైతద్ధార్యతే విశ్వం త్వయేతద్ధార్యతే జగతే త్వయేతత్పాల్యతే దేవి త్వమత్యంతే చ సర్వదా విసృష్టౌ సృష్టిరూపా త్వం స్థితిరూపా చ పాలనే తథా సంహృతిరూపాంతే జగతోస్య జగన్మయే మహావిద్యా మహామాయా మహామేధా మహాస్మృతిః మహామోహా చ భవతి మహాదేవీ మహేశ్వరీ ప్రకృతిస్త్వం చ సర్వస్య గుణత్రయ విభావినీ కాలరాత్రిర్మహారాత్రిర్మోహరాత్రిశ్చ దారుణా త్వం శ్రీస్త్వమీశ్వరీ త్వం హ్రీస్త్వం బుద్ధిర్బోధలక్షణా లజ్జా పుష్టిస్తథా తుష్టిస్త్వం శాంతిః క్షాంతిరేవ చ కత్కినీ శూలినీ గోరాగదినీ చక్రిణీ తథా శంఖినీ చాపి నీవాన భుషుంతీ పరిఘాయుధా సౌమ్యా సౌమ్యతరాశేష సౌమ్యేత్యస్త్వతి సుందరీ పరాపరానాం పరమా త్వమేవ పరమేశ్వరీ యచ్చ కించిత్ క్వచిత్ వస్తు సదసత్వాఖిలాత్మికే తస్య సర్వస్య యా శక్తిః సా త్వం కిం స్తూయసే మయా యయా త్వయా జగత్త్రష్ట జగత్పాత్యత్తియో జగతే సోపి నిద్రావశం నీతః కస్త్వాం స్తోతుమిహేశ్వరః విష్ణుః శరీరగ్రహణమహమీశాన ఏవ చ కారితాస్తేతయోస్తత్వం కస్తోతుం శక్తిమాన్ భవేత్ ప్రబోధం చ జగత్వాని నియతామచ్యుతో లఘు బోధశ్చ క్రియతామస్య హంతుమేతౌ మహాసురౌ ఋషిరువాచ ఏవం స్తుతా తదా దేవీ తామసీ తత్ర వేత్కసా విష్ణోః ప్రబోధనార్థాయ నిహంతుం మత్కుకైతభౌ నేత్రాస్య నాసికా బాహు హృదయేభ్యస్తథోరసః
Nirgamyada kau brahmano vyakta janmayaha uttastau ca jagannatastaya mukto janardanaha ekarnave kishayana tatastatadrishe chatau matkukaita bhauturatmana vati virya parakramau prothrakte kshanavattum brahmananchanitodyamau samuttaya tatastavya yuthe bhagavan harihi panchavarsha sahasrani bahu praharano vipuhu tavapyatti balonmattau mahamaya vimohitau uktavantau varosmattau vriyatamiti keshavam shri bhagavanu vacha bhavetamatya metushtau mama vadyavupavati kimanyena varenatra etavadhivritam maya Rishiruvacha vanchitabhyamiti tada sarvamapo mayam jagate vilokyatabhyam gadito bhagavan kamalekshanaha avanjahina yatrorvi salilena paripluta Rishiruvacha tatetyuktva bhagavata shankha chakratatabhrita Prena vaichinne jagane shirasitayoho evamesha samutpanna brahmana samstuta svayam tabhavamasya devyastu bhuya shrunu vadamite aim om om shri jagadambarpanamastu om atha tvidiyodhyayaha Om Matyama Charitrasya Vishnu Rishihi Mahalakshmir Devata Ushnik Chandaha Shakampari Shaktihi Durga Bicham Vayustatvam Yachurveda Swarupam Shri Mahalakshmi Prityartham Arthate Chape Viniyogaha Dhyanam Om Akshasrak Parashungate Shukulisham Patman Tanukundikan Dandam Shaktimasincha Charmachalachan Kandam Surapachanam Shulam Bashashudashane Tadadadim Hastaif Pravala Prapam Seve Sairipamartini Mihamaha Lakshmim Sarochastidam Om Namaschandikayai Om Rim Rishiruvacha Deva Suramaput Yuttam Purnamaptasadam Pura Mahishe Surana Matipe Devanan Chaburantare Tatra Surair Mahavir Yair Deva Sainyam Varachitam Chitva Chasakalan Devan Indro Poon Mahisha Suraha Tadaparachita Deva Patmayonim Prachapatim Puraskritya gadas tatra yatre shakarutatvachau yata vrittandayos tatvan mahisha suracheshtidam tridasha kathayama surdeva pipavavistaram suryendraknya lilindu nayyamasya varunasya cha anyeshan cha tikaran sasvayameva titishtadi Svarga niragrida sarvidina divagana puvi vicharantiya tamartya mahishina duratmana etatva khatitam sarva mamarari vicheshtitam sharanauva prapannasmo vatastasya vichintyatam itannisham yadevanau vacham simathusudanaha Chakarakopam shampuscha prukuti kudilananao Dadodikopapurnasya chakrino vadanattataha Nischakrama mahatte cho brahmana shankarasya cha Anyeshan chaiva devanam shakradinam shariratha Nirgatam sumahatte chastat chaikhyam samakachata Ativate cha sakhutan chvalantamiva parvatam Tatrushusti suras tatra chvala vyapta dikantaram Atulantatra tatte cha sarvativa shariracham
ekastantata punari vyapta lokatrayam trisha yatapuccham pavanti chastina cha yatatanmukham yam yena cha pavankesha bahavo vishnude chasa saumyena stanayor yukmam matyan chaintrena cha pavate varunena cha chankuru nidam pasti chasa puvaha brahmanasti chasa patau tatanguljor kati chasa vasunan chakarankulyah kaupirena cha nasika dasya studanta samputa pracha patyena je chasa nayana tridayan chakne tatha bhavakati chasa pruvau chasantya yosti chasvana vanilasya cha anyeshan chaiva devanam sampavasti chasam shiva tadasamasta devanam dechorashi samutpavam tau vilokyamutam prapuramara mahishartitaha tado deva tatustasye svani svanyayutani cha shulam shulat vinishkrishya tatau dasye pinakatraka chakran chatattavam krishna samutpatya svachakrataha shankhan chavaruna shaktin tatau dasye hudashanaha maruto tatavam chapam panapurni tathe shuti Patramintras samutpatya kulishata marathipaha tadau dasyai sahasraksho khandamairavatat kachat kaladantat yamutantam pashanchamupatir tadau prachapadischakshamalan tadau brahma kamantalum samastaroma kupeshu nicharashmin divakaraha kalaschatattavam khatkantasye charmacha nirmalam kshirotaschamalam haramachari chatatam pare chutamanintatha divyan kuntalikatakani cha artachantran tatha shupran kiyuran sarvabahushu nupurau vimalau tatvat kraiveyakkamanuttamam Anguliyaka ratnani samasta svangulishu cha Vishwakarma tadau dasye parashunchati nirmalam Astranyaneka rupani tathapetyan cha tamshanam Amlana pankha cha malam shirasyurasi cha param Adajaj chaladis dasye pankha chanchati shupanam Himavan vahanam simham ratnani vivithani cha tadavashunyam suraya panapatranthanathipaha cheshasarvanakesho mahamani vibhushitam nagaharan tadau dasye tatteva pridivimimam anyairavi surair devi bhushanairayutaistatha Samanidananato chai sataha sammuhurmuhu Tasyanatena korena kritsnama puritannapaha Amayatati mahata pratishatto mahanaphut Chukshupustakalaloka samutras chachakampire Chachalavasuta chelusakalas chamahitaraha Chayedi devas chamuta damu chusimha vahinim Tushtur munayas chayna bhaktinam ratma murtayaha Trishtva samastam sankshuptan trailokya mamararayaha Sannattha kila sainyaste samustas turutayutaha Ah kimetati tikrota tapashya mahishasuraha Apyata vatatam shaptamashe shairasurair hridaha Satata shadato divyu vyaptalo katrayan tvisha Pata krantya natapuvan kirito likitam param Shobita shesha patalan tanurcha nisvanenatam Disho puchasahasrena samantat vyapya samstitam
ददः प्रववृचे युद्धन्तया देव्यासुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरम् महिषासुरसेनानिश्चिक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्कबलान्वितः रतानामच्युतैषद्भिरुतक्राख्यो महासुरः अयुध्यतायुधानाञ्च सहस्रेण महाहनुः पञ्चाशत्भिश्च नियुतैरसिलो मा महासुरः अयुधानां शतैषद्भिर्पाष्खलो युयुधेरने कचवाचि सहस्रौखैरनेकैः परिवारतः वृतो रतानां घोट्या च युते तस्मिन् युध्यत पितालाख्यो युतानां च पञ्चषद्भिरथायुधैः युयुथे संयुगे तत्र रतानां परिवारतः अन्ये च तत्रायुतशो रतनाकः यैर्वृताः युयुथुः संयुगे देव्यास्तः तत्र महासुराः कोटिकोटिसहस्रैस्तु रतानां तन्दिनां तथा हयानां च वृतो युत्ते तत्राभून्महिषासुरः धूमरैफिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुथुः संयुगे देव्या खत्कैः परशुपक्षिशैः केचिच्च शिक्षिपुःशक्तिः केचित्पाशांस्तथा परे देवीं खत्खप्रहारैस्तु देतां हान्तुं प्रचाक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चान्तिका लीलयैव प्रचिच्छेदनि च शस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मूर्छासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो तु तशतो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विवहुताशनः निःश्वासान्मुमुचेयंश्च युध्यमानारणेऽम्बिका त एव सत्यः सम्पूता कना शतसहस्रशः युयुठोस्ते परशुभिर्भिन्दिपालासि पत्तिशैः नाशयन्तो सुरकना देवी शक्ष्युपबृंहिताः अवातयन्तपतहान्कना शङ्खांस्तथा परे वृतकांश्च तथैवान्ये तस्मिन् युथमहोत्सवे ततो देवी त्रिशूलेन कतया शक्तिरुष्टिभिः खत्कातिभिश्च शतशो निचखानमहापुरान् पातयामास चैवान्यां खन्तास्वनविमोहितान् असुरान् भुवि पाशेन फत्वा चान्याकर्षयत् द्विता कृतास्तीक्ष्णाैः खत्कपातैस्तथा परे विबोधितानि पातेन कतया भुवि शेरते वेमुश्च केचित् रुधिरं मुसलेन भृशं हताः केचिन्निपतिथा भूमौ भिनः शूलेन वक्षसि निरन्तराश्वरौखेन कृताः केचित्रनाचिरे सेनानुकारिणः प्राणान्मुचुस्त्रिरशार्तनाः केषाञ्चित्पाहवश्छिन्नाश्छिन्ना ग्रीवास्तथा परे शिरांसि भेतुरन्येषामन्ये मध्ये वितारिताः विच्छिन्नचङ्कास्त्वपरे पेतुरुर्व्यां महासुराः एकपह्वक्षिक्षरणाः केचित् देव्यात्विता कृताः चिन्नेऽपि चान्ये शिरसि पत्तितः पुनरुत्थिताः ननतुश्चापरे तत्र युक्ते दुर्यल्लयाश्रिताः खपन्ताश्चिन्नशिरसः खत्कशक्तिर्ष्टिपानयः तिष्ठदिष्टेदि भाषन्तो देवी मन्ये महासुराः पादितैरतनाकाश्वैरसुरैश्च वसुन्धरा अकम्या सा भवत्तत्र यत्रा भूत्सा महारणः
Shonitau kamaha natyas satyas tatra prasusruhu Matye cha surasainyasya varana suravachinam Kshanena tanmaha sainyam asuranam tathampika Ninye kshayayata vannistrinataru mahachayam Sachasimho mahanatamutrachyantutake saraha Sharire pyo marari namasu nivavichinvati Devya ganais chatais tatra kritai yuthantatha suraihi Yathai shantutushur devav pushpavrishti mucho divi Om Shri Chakatamparpa namastu Om Tritiyodhyayaha Om Namaschandikayai Om Rishiruvacha Nihanyamanan Tatsainyam Avalokya Mahasuraha Shenani Shchikshurah Kobad Yayau Yudhumadambikam Sadevim Sharavarshena Vavarsha Samare Suraha Yathamerugire Shringan Toya Varshena Toyadaha Tasya chitva tato devi lila yaiva sharotkaran jaghana turagan banair yandaran chaiva vajinam chicheda chadanu sadyotvajan chadi chamutritam vivyada chaiva gatresu chinna dhanvanamashugaihi Chachinna dhanva virato hata shvohata saratihi Abhyadavata tandevin khadga charmadharo suraka Simha mahatya khadgena dikshna dharena murdhani Ajagana puje savye devi mapyadivegavan Tasyah khadgena Gopujam prapya papalan rupanandana Tato jagraha shulam sakupa dharuna lochanaha Chikshe pachachattas tattu badra kalyam mahasuraha Jajvalyamanan tejobi ravi bimbamivambarat Trishtva tadharpata chulan devi shulama munchata Tena tachata dhanitam shulam sacha mahasuraha Hate tasmin mahavirye mahishasya samupatav Ajagama gajarudhas chamarastrida shardhanaha Sobhi shaktim umochata devyas tamam vikatrutam Hunkara bihadam bhumav pataya Masa nishprapam Bhagnam shaktin nipatitan Trishtva krodha saman vidaha Chikshe bachama rashulam banais tatapisachinat Tatasimhasa mutpatya gaja gumpantare stitaha Bahu yudhe na yudhe teno chaistrida sharina Yudhyamanau tatastau tu tasman nagan mahingatau Yuyudhate di samprapdau praharai ratijdarunaihi Tato vegat kamutpatya nipatya chamrugarina Karaprahare nashiras chamarasya prithakritam Udakras Charane devya shila vriksha dibhirhataha Thandanta mushtita laischaiva karalascha nipatitaha Devikhriddhakata padais chorna yamasa chodhatam Pashkalam binti palena vanais tamranta dandakam Ugrasya mukra viryancha tatai vacha mahahanam Trinetracha trishulena jagana parameshwari
बिडालस्यासिनाकायात् पातयामास वैशिरः दुर्धरन् तुर्मुखं चोपाव शरैर्निन्येयमक्षयम् एवं संक्षीयमाने तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण कुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्याञ्च विदारितान् वेगेन कांश्चित्तपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्यप्रमदानीकमभ्यदावतसोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिकाम् सोऽपि कोपान् महावीर्यः कुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेपचननाद च वेगेन भ्रमण वेगभ्रमणविक्षुण्णमहीतस्य व्यशीर्यथ लाङ्गूलेन हतश्चाब्दः प्लावयामास सर्वतः धुतशृङ्गविभिन्नाश्च गन्धं गण्डञ्ययुर्गणाः श्वासानिलास्ताश्शतशो निभेदुर्नभसोच्चलाः इदि क्रोधसमात्मादपापतन्दं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् साक्षिप्त्वा तस्य वैपाशं तम्बबन्तमहासुरं तत्याजमाहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत् सद्यो यावत् तस्याम्बिकाशिरः चिनत्ति तावत् पुरुषः खड्गपाणिरतृष्यत तथ एवाशु पुरुषं देवी चिच्छेदसायकैः ताङ्गड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहं तञ्च गर्ज जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषौ वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्मादा चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जघासारुणलोचना ननार्द चासुरस्सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूतरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं मतोद्धूतमुगरागाकुलाक्षरम् देव्य उवाच गर्ज गर्ज क्षणं मूढमधु यावत् पिबाम्यहम् मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पथाक्रान्तस्तया निजमुखात्तत अर्धनिष्क्रान्त एवासीद् देव्या वीर्येण संवृत्तः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्चित्वा निपातितः ततो हाहा कृतं सर्वं दैत्यसैन्यन्ननाश तत् प्रहर्षञ्च परं जग्मुः सकला देवतागणाः
तुष्टु वुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुश्चाप्सरोगणाः ॐ श्रीजगदम्बार्पणमस्तु. अथ चतुर्थोऽध्यायः. ॐ नमश्चण्डिकायै. ॐ ऋषिरुवाच, शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या. तान् तुष्टुवः प्रणति नम्रशिरोद्धरां सा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहाः. देव्यायया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या. तामम्बिकामखिलदेवमहर्षि पूज्यां भक्त्या नतास्म विदधातु शुभानि सा नः. यस्याः प्रभावमतुलं भगवाननन्तो ब्रह्माहरश्च न हि वक्तुमलं बलं च. सा चण्डिकाखिलजगत्परिपालनाय नाशाय चाशुभवयस्य मतिं करोतु. या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः. श्रद्धा सतान् कुलजनप्रभवस्य लज्जातान् त्वान्नतास्म परिपालय देवि विश्वम्. किं वर्णयाम तव रूपमचिन्त्यमेतत्किञ्चातिवीर्यमसुरक्षय कारि भूरि. किञ्चाहवेषु चरितानि तवाति यानि सर्वेषु देव्यसुरदेवगणाधिकेषु. हेतुः समस्तजगतान् त्रिगुणापि दोषैर्न ज्ञायसे हरिहराधिभिरप्यपारा. सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या. यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी. स्वाहा शिवै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वधा च. या मुक्तिहेतुरविचिन्त्य महावृता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः. मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी. शब्दात्मिका सुविमलघ्यजुषान्निधानमुद्गीथरम्यपदपाठवतां च साम्नाम्. देवी त्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमार्थिहन्त्री. मेधासि देवि विदिताखिलशास्त्रसारा. दुर्गासि दुर्गभवसागरनौरसङ्गा. श्रीः कैटभारिहृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा. ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारिकनकोत्तमकान्तिकान्तम्. अत्यद्भुतं प्रहृतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण. दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालमुद्यच्छ शाङ्कसदृशच्छवियन्न सद्यः. प्राणान्मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन. देवि प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि. विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य. ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति बन्धुवर्गः. धन्यास्त एव निभृतात्मज भृत्यदारा येषां सदाभ्युदयदा भवती प्रसन्ना. धर्म्यानि देवि सकलानि सदैव कर्माणि यत्यादृतः प्रतिदिनं सुकृती करोति.
Svargam prayati chatato bhavati prasada lokatrayepi phaladananu devitena. Durge smrita harasi bhitima shesha janto swastai smrita mati mati vashubhanta dasi. Daridrya dukkha bhaya harini katvadanya sarvopakara karanaya sadardra chitta. Ebhir hatai jagadupaiti sukhanta thaite kurvantu nama narakaya chiraya papam. Sangrama mrityum adhigamya divam prayantu matveti nuna mahitan viniham sidevi. Drishtvaiva kinna bhavati prakaroti bhasma sarvasurana rishuyat prahinoshi shastram. Lokan prayantu ripavopihi shastra puta ittham matir bhavati teshvahi teshu sadhvi. Khadga prabhanikara visphuranaistatho kraishu lagra kanti nivahena drisho suranam. Yannagata vilayamam shumadindu khanda yogyanantava vilokayatanta detat. Durvritta vritta shamanantava devi shilam rupanta thaitada vichintya matulya manyaihi. Viryancha hantra rita deva parakramana vairishva piprakatitaiva dayatvayetham. Kenopama bhavatu tesya parakramasya rupancha shatru bhayakaryati harikutra. Chitte kripa samar nishturata cha drishta twayeva devi varade bhuvanatrayepi. Trailokya metadakhilam ripunashane natra tantvaya samaramurthani tepi hatva. Nita divam ripugana bhayam apyapastam asmakamun madasurari bhavan namaste. Shulena pahi no devi pahi khadgena chambike. Ghanta swanena naf pahi chapajjani swanena cha. Prachyam raksha praticyancha chandike raksha dakshine. Brahmanenatma shulasya uttarasyanta theshwari. Saumyaniyani rupani trailokye vicharantite. Yani chatyanta ghorani tairakshas mams tatha bhuvam. Khadga shula gadadini yani chastrani tembike. Karapallava sangini tairasman raksha sarvataha. Rishiruvacha evam stuta surai divyai kusumair nandanod bhavaihi. Archita jagatan dhatri tatha gandhanulepanaihi. Bhaktya samastai stridashair divyair dhupai sudhupita. Prah prasada sumukhi samastan pranatan suran. Devyuvacha vriyatan tridasha sarve yadas matto bhivanchitam. Deva uchuhu. Bhagavatya kritam sarvan nakinchidavashishyate yadayanni atashatru rasmakam mahishasuraha yadi chapi varodeyas tvayasmakam maheshwari samsmrita samsmrita tvanno himsethav paramapadaha yascha martyasta vairebhistvam stoshyatyamalanane. Tasya vittarthi vibhavair dhanataradi sampadam. Vriddhaye smat prasannatvam bhavethas sarvadambike. Rishiruvacha iti prasadita devair jagatorthe tathatmanaha. Tathet yuktva bhadrakali babhuvantarhita nripa. Ityetat kathitham bhupa sambhuta sayatha pura. Devi deva sharirebhyo jagatraya hitaishini punascha gauri dehatsa samudbhuta yatha bhavat vadhaya dushta daityanan tatha shumbha nishumbhayoho rakshanaya cha lokanan devanam upakarini
तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ श्री जगदम्बार्पणमस्तु अथ पञ्चमोऽध्यायः ॐ उत्तमचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थं कामार्थे जपे विनियोगः अथ ध्यानम् ॐ घण्टाशूलहलानि शङ्खमुसले चक्रं धनुःसायकं हस्ताब्जे दधतीं घनान्तविलसच्छीतांशुतुल्यप्रभां गौरीदेहसमुद्भवान् त्रिजगतामादारभूतां महापूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनी ॐ नमश्चण्डिकायै ॐ क्लीं ऋषिरुवाच पुरा शुम्भरिशुम्भाभ्यामसुराभ्यां शचीपतेः त्रैलोक्यैयज्ञभागाश्च हृतामतबलाश्रयात् तावेव सूर्यतां तत्त्वदधिकारं तथैन्दवम् कौबेरमथ याम्यं च चक्राते वरुणस्य च तावेव पवनर्धिं च चक्रतुर्वह्नि कर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः हृदाधिकारास्तदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथा पत्सु स्मृताखिलाः भवतां नाशयिष्यामि तक्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुवुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततन्नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्सनायै चैन्दुरूपिण्यै सुखायै सततन्नमः कल्याण्यै प्रणतामृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततन्नमः कतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै नमो नमः
या देवी सर्वभूतेषु तृष्णा रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षान्ति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षान्ति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु क्षान्ति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु जाति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु जाति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु जाति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लज्जा रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लज्जा रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लज्जा रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शांति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शांति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु शांति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धा रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धा रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु श्रद्धा रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु कांति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु कांति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु कांति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु वृत्ति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु वृत्ति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु वृत्ति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु स्मृति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु स्मृति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु स्मृति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु दया रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु दया रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु दया रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तुष्टि रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तुष्टि रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु तुष्टि रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु मात्र रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु मात्र रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु मात्र रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु भ्रांति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु भ्रांति रूपेण संस्थिता नमस्तस्यै नमो नमः या देवी सर्वभूतेषु भ्रांति रूपेण संस्थिता नमस्तस्यै नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततन्तस्य व्याप्ति देव्यै नमो नमः चितिरूपेण या कृत्स्थमेतद्व्याप्य स्थिता जगत् नमस्तस्यै नमो नमः चितिरूपेण या कृत्स्थमेतद्व्याप्य स्थिता जगत् नमस्तस्यै नमो नमः चितिरूपेण या कृत्स्थमेतद्व्याप्य स्थिता जगत् नमस्तस्यै नमो नमः स्तुतासुरैः पूर्वभीष्ट संशया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्धततैत्यतापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वावदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवाभियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याय यौतो ये चाह्नव्या नृपनन्दन साब्रवीतान् सुरान् सुभ्रूर्भवद्भिस्तूयतेऽत्रका शरीरकोशतश्चास्य समुद्भूता ब्रवीच्छिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका
कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्या विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिका परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डमुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्रीमहाराज भासयन्ति हिमाचलं नैव तादृक्वचिद् रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां च सुरेश्वर स्त्रीरत्नमति चार्वङ्गी द्योतयन्ती दुशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तान् भवां द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्धरात् पारिजाततरुश्चायं तथैवोच्चैः श्रवाहयः विमानं हंस संयुक्तमेतत् तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतं निधिरेष महापद्मः समानीतो धनेश्वरात् किञ्चल्किनिन्ददौ चाब्धिर्माला ममलान पङ्कजां छत्रं ते वारुणङ्गेः काञ्चनस्रावि तिष्ठति तथा यंस्यन्द नवरो यः पुरासीत् प्रजापतेः मृत्यो हृत्क्रान्तिदानाम शक्तिरीशत्वया हृता पाशः सलिलराज्यस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससी एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषां कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सदा स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या साकत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने ताञ्च देवीं ततः प्राह लक्षणं मधुरया गिरा दूत उवाच देवि दैत्येश्वरशुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यादिः स यदाह शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वान् नृपाश्नामि पृथक् पृथक् त्रैलोक्येवलरत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृतं देवेन्द्रवाहनम् क्षीरोत्मथनोद्भूतमश्वरत्नं ममामरैः उच्चैश्रवतं संज्ञं तत् प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतान् त्वां देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मा वा ममानुजं वापि निशुम्भमुरुविक्रमम् भजत्वं चञ्चलापाङ्गिरत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्त्वा सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रायये दन्धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चिदवयोदितम् त्रैलोक्याधिपतिशुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो माञ्जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो वा महाबलः माञ्जित्वा किञ्चिरेणात्र पाणिन् गृह्णातु मे लघु दूत उवाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठे दग्रे शुम्भविशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानां वैयुधि तिष्ठन्ति सम्मुखे देवि किं पुनस्त्री त्वमेकिका इन्द्राद्या सकला देवास्तत्थुर्येषां न संयुगे शुम्भादीनां कथं तेषां स्त्री प्रयास्यति सम्मुखम् सात्वं गच्छमयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः
केशाकर्षण निर्धूर्त गौरवामा गमिष्यसि देव्योवाच एवमेतद्बलि शुंभो निशुंभश्चापि तादृशः किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छमयोक्तं ते यदेतत्सर्वमादृतः तदा चक्ष्वासुरेन्द्राय सत युक्तं करोतु तत् ॐ श्रीजगदम्बार्पणमस्तु ॐ ह्रष्ट्युत्यायः ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदूतुमर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तत्वाख्यमाकर्ण्यासुरराट्टतः सक्रोधः प्राह दैत्यानामतिपन्थूम्रलोचनम् हेतूम्रलोचनाश्रुत्वं स्वसैन्यपरिवारितः तामानयत्पलात्तुष्टाङ्कीशाकर्षणविह्वलां तत्परित्राणदः कश्चित् यदि वोत्तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्रस्ततः शीघ्रं स दैत्यो धूम्रलोचनः पृथःष्ट्या सहस्राणामसुराणान्द्रुथैययौ स दृष्ट्वा तान् ततो देवीं तुहिनाचलसंस्थितां जगदोच्छैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्या च भवति मत्भर्तारमुपैष्यति ततो बलान्नयां येष केशाकर्षणविह्वलाम् देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलानयसि मामेवं ततः किं ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽप्यथावतामसुरुतुम्रलोचनः हुङ्कारेणैव तं भस्म स चकाराम्बिका तदा अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका पवार्षसायकायस्तीक्ष्णायस्तथा शक्तिपरश्वथैः ततो दुचशथाः कोपात् कृत्वा नादं सुभैरवं पपाथासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित्कर प्रहारेण दैत्यानस्येन चापरान् आक्रान्त्य चातरेणान्यान् जघानसमहासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरि तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ चरुतिरङ्कोष्ठाडन्येषान्धुतकेसरः क्षणेन तत्बलं सर्वं क्षयन्नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतन्तूम्रलोचनं बलञ्चक्षयितं कृत्स्नं देवी केसरिणा ततः चुखोपदैत्यतिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास स च तौ चन्दमुण्डौ महासुरौ हे चन्द हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानी यथा लघु केशेष्वकृष्य भत्वा वा यदि वसंशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बध्वा गृहीत्वा तामथाम्बिकाम् ॐ श्रीजगदम्बार्पणमस्तु अथ सप्तमोऽध्यायः ॐ नमः चण्डिकायै
ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्या षण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायैरभ्युद्यतायुधाः ततृशुस्ते ततो देवी मेषद्धासां व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासधरास्तथान्येतत् समीपकाः ततः कोपञ्चकारोच्चैरम्बिका तानरीं प्रति कोपेन चास्या वदनमशीवर्णमभूत् तदा भ्रुकुटीकुटिलात्तस्या ललाटफलकातृतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रघट्वाङ्गधरा नरमाला विभूषणा द्वीपि चर्मपरिधाना शुष्कमांसाति भैरवा अतिविस्तारवदना जिह्वा ललनभीषणा निमग्ना रक्तनयना नादा पूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षैतत्फलम् पाष्णिग्राहाङ्कुशग्राहयोधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधन् तुरगैरथं सारथिना सह निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यति भैरवम् एकं चक्राह केशेषु ग्रीवायामथ चापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोथयते तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन चक्राहरुषा दशनैर्मथितान्यपि बलिनां तत्फलं सर्वमसुराणां दुरात्मनां ममर्दा भक्षयच्छान्यानन्यांश्चाताडयत्तदा असिना निहताः केचित् केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्दाग्राभिहतास्तथा क्षणेन तत्फलं सर्वमसुराणान्यपातितम् दृष्ट्वा चण्डोभितुत्रावतां कालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमाणानि तन्मुखम् बभूर्यथार्कबिम्बानि सुबहूनि घनोधरम् ततो जहासातिरुषा भीमं भैरवनादिनी कालीकरालवदना दुर्दशदशनोज्ज्वला उत्थाय च महासिंहं देवी षण्डमथावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोभ्यदावत्तान् दृष्ट्वा चण्डन्यपातितम् तमप्यपातयद्भूमौ सा घट्काभिहतम् उषा अथ शेषम् ततः सैन्यम् दृष्ट्वा चण्डन्यपातितम् मुण्डम् च सुमहावीर्यम् दिशो भेजे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकाम् मया तवात्रो प्रहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भन् निशुम्भं च हनिष्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितं चण्डिका वचः यस्माच्छण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि ॐ श्रीजगदम्बार्पणमस्तु अथ अष्टमोऽध्यायः ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच छन्दे च निहते दैत्ये मुन्दे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपरिधानचेतः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः
adya sarva balair daitya shadashitir udhayudhah kambunan chaturashitir niryantu svabalai vratah koti viryani pancha shadasuranam kulani vai shatan kulani dhaumranam nirgachantu mamaknyaya kalakadhau ardhamaurva kalakeyastata surah yuddhaya sajja niryantu agnyaya tvarita mama ityajnyapya surapati shumbho bhairavashasanaham nirjagama mahasainya sahasrair bahubir vrtaham ayantan chandika drishtva tatsainyamati bhishanam jyasvanaih purayama sadharani gaganantaram tatasimho mahanadamati virakatan nirpam Ganta svanena tan nada mambika chopa brahmayat dhanurja simha ganta nan nada purita dhinmuka ninadair bhishanair kari jikke vistarita nana tinnadamu tinna tanna tanninadamu pashrutya daitya sainyaish chaturdisham devi simhastata kari saroshaih parivarita etasminnantare bhupa vinashaya suradvishan bhavaya marasimhana mati virya balandvitah brahmesha guha vishnunam tatendrasya cha shaktayah sharire bhyo vinishkramya tatrupaish chandikayayuh yasya devasya yatrupam yata bhushava bhushanavahanam tadvadeva hita chakti rasuran yodhumayayau hamsa yukta vimana gre saksha sutra kamandaluh ayata brahmana shaktir brahmani tyabhidiyate maheshwari vrsharudha trishula varadharini mahahivalaya prapta chandra rekha vibhushana kaumari shakti hasta cha mayura varavahana yodhumabhyayau daitya nambika guhya rupini tataiva vaishnavi shaktir garudo parisamsthita shankha chakra gada shangha khadga hasta vyupayayau yajna varaha matulam rupam yabhibrato hare shakti sapyayayau tatra varahim bhiprati tanum narasimhi narsimhasya bhiprati sadrisham vapuhu prapta tatra sadhakshe pakshitta nakshatra samhatihi vajrahasta tathaiva indri gajarajo paristhita prapta sahasranayana yata shakrastathaiva sa tatat parivartasta birisha no deva shaktibihi hanyantam asura shigram mama pritya chandikam tato devi shariratu vinishkratta tibhishana chandika shattiratyugra shiva shataninadini sachaha dhumra jatila misha nama parajita dutatvangaccha bhagavan pashvam shumbhani shumbhayo bruhi shumbhan nishumbhan cha danavavati garvitau yecha nedanavas tatra yuddhaya samupasthita trailokyam indro labatan devas santuha virbhujaha yuyam prayata patala yadi jivitu michchata bala bale padata chet bhavanto yuddhakankshinah tada gacchata tripyantu machiva pishite navah yato niyukto dautyena taya devya shiva svayam shivadutiti lokesmin stata sakhyati magata te pishrutva vacho devya sharvakhyatam mahasurah amarsha purita jagmur yatra katyayani sthita ततः प्रथममेवाग्रे शरशक्तिष्टिवृष्टिभिः ववर्षुरुद्धतामर्षास्तान् देवीमरारयः स च तान् प्रहितान् बाणान् चूलशक्तिपरश्वधान् चिच्छेदलीलया द्वाता धनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् कत्वाङ्गापोतितांश्चारीं कुर्वयन्ति विरचत् कत्वाङ्गपोतितांश्चारीं कुर्वति व्यचरत्तदा कमण्डलुज्जलाक्षेपहतवीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रून् येन येन स्मधावति महेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी
दैत्यान् जघान कौमारी तथा शक्तृतिकोपनां तथा शक्त्यतिकोपनां ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां रुधिरौघ्रप्रहर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या न्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही च चाराजौ नादापूर्णदिगम्बरा चन्दाट्टहासैरसुरा शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्चखादाथ सा तदा इति मातृगणन् क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वा द्युपायैर्विविधैर्नेषु देवारिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योधुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणो महासुरः युयुधे स गदापानिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रीस्ववज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्याशु बहु शुश्रावशोनितं समुत्थस्तुस्ततो योधास्तत्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातादिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा वबाह रक्तं पुरुषास्ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदयातादयामास ऐन्द्रीतमसुरेश्वरं वैष्णवीचक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासर्वैः शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वा एवाहनत्पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वौ रक्तौघस्तेन सञ्क्षतशोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमं तान् विषन्नान् सुरान् दृष्ट्वा चन्दिका प्राहसत्वरम् उवाचकारीं चामुन्दे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्धोः प्रतीच्छत्वं वक्त्रे नानेन वेगिना भक्षयन्ती च ररणे तरुत्पन्नान् महासुरान् एवमेष क्षयन् दैत्यः क्षीररक्तो गमिष्यति भक्ष्यमानास्त्वया चोक्र न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तान् ततो देवी शूलेनाभिगजानहम् बिजघानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चन्दिकां न चास्यावेदनाञ्चक्रे गदापातोल्पिकामपि तस्या हतस्य देहात्तु बहु शुश्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुन्दा सम्प्रतीक्षति मुखे समुद्गता येऽस्य रक्तपातान् महासुराः तांश्चखादाथ चामुण्डा पपौ तस्य च शोणितं देवीशूलेन वज्रेण बाणैरसिभिर्हृष्टिभिः जघानरक्तबीजन्तं चामुण्डापीतशोणितं सपपातमही पृष्टे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषां मातृगणो जातो ननर्ता सन्मधोद्धतः ॐ श्रीजगदम्बार्पणमस्तु अथ नवमोऽध्यायः ॐ नमश्चन्दिकायै ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्या चरितमाहात्म्यं रक्तबीजवताश्रितं
भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकारशुम्भो यत्कर्म निशुम्भश्चाधिकोपमः ऋषिरुवाच चकारकोपमथुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चावे हन्यमानं महासैन्यं विलोक्यमशमुद्वहम् अव्यथावनिशुम्भोतमुख्ययासुरसेनया तस्या कृतस्तथा पुष्टे पार्श्वयोश्च महासुरा सन्दष्टौष्टपुथा कुर्था अन्तुं देवीमुपाययुः आजगाम महावीरशुम्भो विश्वबलैर्वृतः निहन्तुं च निकान् कोपा कृत्वा युक्तान्तु मातृभिः ततो युत्तमचीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमचीवो ग्रमेकयोरिव वर्षतोः चिच्चेतास्तां चरां स्थाप्य चन्दिकास्वशरोत्करैः साधयामास चाङ्गेषु शस्त्रौखैरसुरेश्वरौ निशुम्भो निशितं कत्कच्छर्मच्छादाय सुप्रभम् अथादयन्मूर्तिसिंहं देव्या वाहनमुत्तमम् थादिते वाहने देवी क्षुरप्रेणसिमुत्तमम् निशुम्भस्य शुचिच्चेत चर्मच्छाप्यश्च चन्द्रकम् छिन्ने चर्मणि कत्के च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य जीविता चक्रे चक्रेणापि मुखागता कोपातिमात निशुम्भोत शूलञ्चक्राहदानवः आयं तां मुष्टिपातेन देवी तच्छाप्यचूर्णयत् आवित्यातगतां सोऽपि चिक्षेप चन्दिकां प्रति सापि देव्यास्ति शूलेन भिन्ना पस्मत्वमागता ततः परशु हत्तन्त मायान्तन्दैत्यपुङ्गवम् आहत्य देवी पानौखैरपादयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे प्रथर्यतीव सङ्कृतौ प्रययौ हन्तुमम्बिका शरथस्तथाच्युच्छैर्गृहीत परमायुधैः पूजयष्टाभिरचुलै व्याप्याशेषं पपौ नपः समायान्तं समालोक्य देवी शङ्कमवादयत् जिया शब्दं चापि तनुषच्चकारातीवतुत्सहं पूरयामास ककुपो निजकन्थास्वनेन च समस्तदैत्यसैन्यानां तेजोवतवितायिना ततः सिंहो महानादैत्याचितेपमहामतैः पूरयामास गगनं गान्ततैव दिशो दश ततः काली समुत्पत्य गगनं श्मामतादयत् कराप्यान्तनिनादेन प्रात्सवनास्ते तिरोहिताः अथातः समशिवं शिवदूती चकारः थैशब्दैरसुराष्ट्रेषु शुम्भः कोपं परययौ दूरत् मां तिष्ठतिष्ठेति व्याजहारां विकायत तथा जयेत्यपि हतं देवैराकाशसंस्थितैः शुम्भेन कत्याय शक्तिर्मुक्ता जिवालात् भीषणा आयान्तीव निकूतापासादिरस्ता महोकया सिंहनादेन शुम्भस्य व्याप्तल्लोकत्रयान्तरं निर्गातनिस्वनोकोरो चितवानवनीपते शुम्भमुक्ताञ्चरान् देवी शुम्भस्तत्प्रहिताञ्चरा चिच्चेदस्वशरायुग्रशतशोतसहस्रशः ततः सा चन्दिका कृता शूरेणापि चकानतम् सततापि हतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामाथकार्मुकः आजकानशरार्देवी काली केसरिनन्तता
पुनश्चकृत्वा बाहूना मयूतं तनुजेश्वरः चक्रायुधेन तिथितश्चातयामास चन्दिका ततोपकवती कुर्था दुर्गा दुर्गाठिनाशिनी चिच्छेदेवी चक्राणि स्वशरायस्तायकाञ्चता ततो निशुम्भो वेगेन गता मादाय चन्दिका अप्यथावत वैहन्तुं दैत्यसैन्यसमावृतः तस्या पथत एवाशु कदाचिच्चेत चन्दिका खत्केन शितथारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भमरार्दनं हृति विव्यात शूलेन वेगविद्धेन चन्दिका भिन्नस्य तस्य शूलेन हृदयान् निःसृतो परः महाबलो महावीर्यतिष्ठेति पुरुषो वदन् तस्या निष्क्रामतो देवी प्रहस्य स्वनत्ततः शिरश्चिच्चेत खत्केन ततो सावपतत्पुवि तथ सिंहश्च कातोग्रं तंस्त्राक्षुन्नशिरोतरान् असुरांस्तां तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्ना केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना हेतुस्तथा परे वाराहितुन्तकातेन केचिच्चूर्णीकृता पुवि कन्दन् कन्दन् च चक्रेण वैष्णव्या दानवा कृताः वज्रेण चैन्द्रियहस्ताक्रविंहेन तथा परे केचित् विनाशुरसुरा केचिन्नष्टा महाहवात् पक्षिताश्चापरे काली शिवदूती मृगातिपैः ॐ श्रीजगदम्बार्पणमस्तु। ॐ अथ दशमोऽध्यायः। ॐ नमश्चण्डिकायै। ॐ ऋषिरुवाच इषुम्भैर्निहतं दृष्ट्वा भ्रातरं प्राणसंमितम् अन्यमानं बलञ्चैव शुम्भः क्रुद्धो ब्रवीत् वचः बलावले पदुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे चातिमानिनि देव्योवाच एकैवाहं जगत्यत्र द्वितीया का मम परा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ चक्मुरेकैवासीत् तदाम्बिका देव्योवाच अहो विभूत्या बहुभिर्यरूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठां याजौ स्थिरो भव ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणं सर्ववर्षायशिताय शास्त्रायस्तथा शास्त्राय सुदारुणैः तयोर्युद्धमभूत् भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचेत्यान्यथाम्बिका पञ्चतानि दायित्येन्द्रस्तत्प्रतिघातकर्तृभिः उक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरि पपञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततःशरशतैर्देवी माच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दायित्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादय शतचन्द्रैं च भानुमत् अभ्यदाबद्धदान् देवीन् दायित्यानामधिपेश्वरः
tasya papata eva sukhatkain chitreda chandika danur muktai sitair banai charmachar kakaramalam asvam stapatayama saratham sarathina saha atashvasatata daityas chindadhan bavisarathi chakrahamuttarang goramambika nidhanodhyataha Tida patatas tasya mutkaram nishitai sharai tata piso pyada battam mushtimutyam yavegavan tamushtim patayama sarudaye daitya pungavaha evyastaincha pisade vitale norasya tadayat kalaptahara bihato nipapata mahitale Sakai charaja sahasa punareva tathothitaha Uttatya chapragrayo chair devin gaganamasthitaha Tatra pisa niradhara yoyodhete na chandika Niyuddhankhe tatadaitya chandika chaparasparam Chakkatu pratamam siddhamuni vismaya karakam Tato niyuddhan Vati nam pikasaha upatya brahmayama sachikshe padharani tale sakshipto dharanim prapya mushti mutyam yavegavan apyada pata dushtatma chandika nidhanichaya tamayan tantatu devi sarvadaitya janeshvaram jagat Yam patayama sabhidva shulena bakshasi Sagata suppapator vyam devi shulagra vikshataha Chalayan sakalam prithvim saptitvipam saparvatam Tataprasannam akilam hate tasmindoratmani Sagat svasyamati vapanirbalaincha bhavannabhaha Patamegha solkaye praga samste shamayayu Sarito margavahin yastata samstatrapatite Tatu devagana sarve harshanirbharamanasaha Babugurnihate tasmin gandharva lalitain jaguhu Apadayam sataivanye nanrchuscha saroganaha Punyastatavata suptabho bhutivakaraha Om Shri Jagadambar Panamastu Om Atham Ekadashodhyayaha Om Namaschandikayai Om Rishiruvacha Devyahate Tatra Mahasurendre Sendra Suravanhi Purogamastam Katyayanin Trushtu Varishthala Padvikashi Vaktrabja Vikashita Shaha Devi Prapannartihare Prasida Prasida Matarjakatokhilasya Prasida Vishveshvari Pahi Vishvantvamishvari Devi Characharasya Adhara Bhuta Jagatastvameka Mahiswarupena Yatasthitasi Apam Swarupasthitaya Tvayai Tadapyayate Kritsna Malankhya Virye Tvam Vaishnavi Shaktirananta Virya Vishvastya Bijam Paramasimaya Sammohitam Devi Samastameta Tvam Vai Prasanna Bhuvi Mukti Hetuhu Vidya samasta stava devi bheda striya samasta sakala jagatsu dvayaikaya purita mambayai tatkate stutistavya paraparoktihi sarva bhuta yada devi bukti mukti pradayini tvam stuta stuta yekava bhavantu paramoktayaha sarvasya buddhi rupena janasya hrdi samsthite Svarga pavargade devi narayani namostute Kalakashthadi rupena parinama pradayini Vishvasyo paratau shakte narayani namostute Sarva mangala mangalye shive sarvartha sadike Sharanye triambake gauri narayani namostute
सृष्टि स्थिति विनाशानां शक्ति भूते सनातनी गुणाश्रये गुणमये नारायणि नमोस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्ति हरे देवि नारायणि नमोस्तुते हंसयुक्त विमानस्थे ब्रह्मानी रूपधारिणी कौशाम्बहक्षरिके देवि नारायणि नमोस्तुते त्रिशूलचन्द्राहिदरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नखे कौमारी रूपसंस्थाने नारायणि नमोस्तुते शङ्खचक्रगदाशाङ्गगृहीतपरमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोस्तुते गृहीतोऽग्रमहाचक्रे दंष्ट्रोत्कृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोस्तुते नृसिंहरूपे नोग्रेण हन्तुं दैत्यांकृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रि नारायणि नमोस्तुते शिवदूतीस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोस्तुते दंष्ट्राकरालवदने शिरोमालाविभूषणे चामुण्डे मुन्दमथने नारायणि नमोस्तुते लक्ष्मीलज्जे महाविद्ये श्रथे पुष्टिस्वथे ध्रुवे महारात्रिमहाविद्ये नारायणि नमोस्तुते मेधे सरस्वतिवरे भूतिबाह्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोस्तुते एतत्ते वदनं सौम्यलोचनत्रयभूषितं पातु नः सर्वभूतेभ्यः कात्यायनि नमोस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकालि नमोस्तुते हिनास्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् सा घण्टा पातु नो देवि पापेभ्यो नः सुतानि वा असुरा सर्वसा पङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चन्दिके त्वान्नता वयं रोगानशेषानपहंसि तुष्टारुष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति एतत्कृता यत्कदनं त्वया त्यत्थर्मद्विषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च कात्वदन्या मम त्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्र रयोदस्युबलानि यत्र दावानलो यत्र तथाप्ति मध्ये तत्र स्थिता त्वं परिपासि विश्वम् विश्वेश्वरि त्वं परिपासि विश्वं विश्वात्मिका भारयसीह विश्वं विश्वेशवन्ध्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय नोरिभीतेर्नित्या यथा सुरवथाधु नैव सद्यः पापानि सर्वजगतां प्रशमन्नयाशुत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीत्ये लोकानां वरदा भवा देव्युवाच वरदहं सुरगणा वरयन्मनसेच्छथा तौ वृणुत्वं प्रयच्छामि जगतामुपकारकं देवा ऊचुः
Sarva bhada prashaman trailokyasya kileshvari evameva tvaya karyam asmat vairi vinashanam devyuvacha vaivasvatentare prapte ashtavimshatime yuge shumho nishumbhaschaiva nya utpatsyete mahasurau Nanda Gopa Garhe Jata Yashoda Garbha Sambhava Tatastauna Shaishyami Vindhya Chalanivasini Punarapyati Raudrena Rupena Krativitale Avatirya Hanishyami Vaiprachitam Studanavan Bakshayantyas Chatanukran Vaiprachitan Mahasuran Rakta dantha bhavishyanti radhimi kusumopamaha tato man devata sarge matya loke chamanavaha stuvanto vyaharishyanti satatam rakta dantikam bhuyachashatavar shikya mana vrishtya manam phasi munibhissam stuta bhumau sambhavishyam yayonija Tatashatena netrana nirikshishyamyaham munin kirtaishyanti manuja shatakshimiti mantataha tatohamakila lokamatma deha samudhavaihi harishyami surashakairavashte pranadharakaihi shakambariti vikyatin tadayasyamyaham puvi Tatraiva chavadishyami durgamakyam mahasuram Durga devi ti vikyatan tanme namah bhavishyati Punascha hayada bhimam ropam kratva himachale Raksham sibakshayishyami muninam tranakaranat Tadama munayas sarvesto shyantyannam ramurtayah Bhima devi ti vikyatam tanme namah bhavishyati yadarunakyastrailokye mahabhadham karishyati tadaham bhramaram rupam krtva sankhyeyashatpadam trailokyasya hitarthaya vadishyami mahasuram bhramariti cha malokastadastoshyanti sarvatah Itha yada yada bhada dana vodha bhavishyati tada tada vatiryaham karishyami arisankshayam Om Shri Jagadambar Panamastu Om Atha Dvadasho Dhyayaha Om Namah Chandikayai Om Devyuvacha Evistavaischa manityam soshate yassamahitaha Tasyaham sakalam badham shamaishyam yasamshayam Madukaita banashancha mahishasura gatanam Kirtaishyanti etatvatvadam shumba nishumbayoh Ashtam yancha chaturdashya navam yancha ikachetasaha Shroshyanti chayvaye bhaktya mama mahatyamuttamam Nateshan dushkritan kinjit dushkritottana chapadaha Bhavishyatina daritriyan nache veshtaviyojanam Shatru bhuyona vayantasya dasyuto vanarajataha Nashastra nalato yogat kadachit sambhavishyati Tasman mamaitan mahatmyam patitavyam samahitaihi Shrotam yancha sada bhaktya param svastya yanam mahat Upasargana shesham sumahamari samutpavan Tata trividamutpatam mahatmyam shamayen mama Yatre tatpataye samyang nityamayatane mama Sadana tatti mokshami sannityam tatrame sitam. Balipradane pujaya magni karye mahotsave. Sarvam mamaitan mahatyam uccharyam shravyame vacha. Janata janata vapi balipujay yatakrtam. Pratikshishyam yaham pritya vanhi homan tatakrtam.
शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्विताः सर्वा बाधा विनिर्मुक्तो दानादन्या समन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युक्तेषु जायते निर्भयः पुमानम् ऋपवस्संक्षये यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां महात्म्यं मम शृण्वतां शान्तिकर्माणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु महात्म्यं शृणुयां मम उपसर्गाः शमयान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नाञ्च निर्दुष्ट्रं सुस्वप्नमुपजायते बालग्राहाभिभूतानां बालानां शान्तिकारकं सङ्घातभेदचानृणं मैत्रीकरणमुत्तमं दुर्वृत्तनामशेषाणां बलहानिकरं परं रक्षो भूतापिशाचानां पथाना देवनानशं रक्षो भूतापिशाचानां पथना देवनाशनम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पाख्यधूपैश्च गन्धदीपैस्ततोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षानीरैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेणया प्रीतिर्मे क्रियते सस्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथा रोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युक्तेषु चरितैयन्मे दुष्टदैत्यनिबर्हणं तस्मिन् चुरिते वैरिकृतं भयं पुंसान् न जायते युष्माभिः स्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तस्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दस्युभिर्वावृता शून्ये गृहीतो वापि शत्रुभिः सिंहव्यग्रानुयातो वा वने वा वनहस्तिभिः राज्ञा कृतेन चाज्ञाप्तो वद्यो बन्धागतोऽपि वा आघूर्णितो वा वातेन स्थितः कोते महार्णवे पतत्सु चापि शस्त्रेषु साङ्ग्रामे वृषदारुणे सर्वा बाधासु घोरासु वेदनाभ्यादितोऽपि वा स्मरान् ममैतच्चरितं नरो मुच्येत सङ्कतात् मम प्रभावात् सिंहात्यादस्य वो वैरिणास्तथा दुरादेवा पलायान्ते स्मरतश्चरितं मम ऋषिर्वाच इत्युक्त्वा सा भगवती चण्डिका चन्द्रविक्रमा पश्यतं सर्वदेवानां तत्रैवान्तरधीयत पश्यतं सर्वदेवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्का स्वाधिकारान्यथा पुरा यज्ञभागा भुजः सर्वे चक्रुर्विनहतारयः दैत्याश्च देव्या निहते शुम्भदेवारिपायुधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातलमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपा जगतः परिपालनं तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सायाचिता च विज्ञानां तुष्टा ऋतिं प्रयच्छति व्याप्तं तयेतत् सकलं ब्राह्मांदं मनुजेश्वरा महादेव्या महाकाली महामारी स्वरूपया सैव काले महामारी
Saiva srishtir bhavatyaja. Sthitim karoti bhutanam saiva kale sanatani. Bhava kale nirnam saiva lakshmir vritti pradagrihe. Saiva bhava saiva bhave tata lakshmir vinashayo pajayate. Suta sampujita pushpir ganda dupa dibistata. Dadati vittam putram cha matin dharme tata shubham. Om shambar mastu. Om atha prayodasho dhyayaha dhyanam. Om balar kamandala bhasam chaturbahum trilochanam. Pasham kushavara bitir. Harayantim Shivam Paje Om Namaschandikayai Om Rashirovacha Etate Kathitam Bhupa Devi Mahatmyamuttamam Evam Prabhava Sadevi Ayedandharyate Jagatam Vidya Tathaiva Kriyate Bhagavat Vishnu Mayaya Tayat Pamisha Vaishyascha Tathai Banye Vivekinaham Mohyante Mohitashchaiva Mohameshyanti Chapare Tamupaihi Maharaja Sharanam Parameshwarim Aradita Saiva Narnam Bhoga Svarga Pavargada Markandeya Uvacha Iti tasya vacha shrutva suratasa naradhipaha pranipatya mahabhagan tamarshim shamsita pratam nirvinnoti mamatvena rajya paharanena cha jagama satya sapase sacha vaishyo mahamune sandarshanartham ambaya nadi pulinamasthitaha Sacha Vaishya Sapasepe Devi Soktam Paranjapan Tautasmin Puline Devya Kartva Murtim Mahimayim Arhanan Chakratustasya Pushpadhupagni Tarpanaihi Nirakarau Yatatmanau Tanmanaskau Samahitau Dadatustau Balinchaiva Nijagat Sargupshitam evam samaradhayato srivir varshair yatatmanoho paritushta jagadhatri pratyaksham praharchandika devyuvacha yat prarthyate tvaya bhupatvaya chakulanandana mattastatrapyatam sarvam paritushta dadamite Markandeya uvacha tato vavre narpo rajyam avibhramshyanya janmani atrai vachanijam rajyam kata shatru balam balatam sopi vaishya tato jnanau vavre nirvinna manasaha mametyahamiti prajna sanga vichyutikarakam devi uvacha Svalpai raho pir narpati svam rajyam prapyati bhavana Khatvari puna sthalitam tava tatra bhavishyati Martashchavuya samprapya janma devat vivasvataha Savarniko manur nama bhavan kubi bhavishyati Vaishya varyatvayayascha varo matto bivanchitaha Samprayachhami samsidhyai tava jnanam bhavishyati Markandeya uvacha iti dattva tayor devi yatha bilashitau varam Babuvan tarhita satyo bhaktya taphyam abhishtuta Evan devya varam labdva surataha kshatriyarshabaha Surya janma samasadhya savar nirbhavita manuhu iti dattva tayor devi yatha bilashitau varam babuvan tarhita sadyo bhaktya taphyam abhishtuta
evam devya varanabha suratah kshatriyarshabah surya janma samasadya savar nirbhavita manuho klim om om shri jagadambarpanamastu om atha devi suktam aham rudre birvasu bicharam yahama adityay ruta visvade evaihi aham mitra varuno bhavi bharm yaham indragni aham ashvino bha aham soma mahanasam bhivan yaham tvashta aramuta pushanam bhagam ahanda da mitravinam havishmate supravye yajamanaya sunvate aham rashtri sangamani vasunan chikitushi pratama yakniya ana tama adeva pyadadu Purudra bhuristhatra bhurya aveshayanti mayaso annamattiyo vipashyati yapranitiya im shrunotyuktam amantavo manta upakshiyanti shruti shruta shrathivante evadami Ahameva svayamidam vadami jushtam deve birutamanushebihi yankamayetam tamugram kranomi tam brahmanam tam rishim tam sumedham aham rudra yadanurata nomi brahmat visheshara vehantava Aham jana aya samadam kranom yaham dyava apratidi avivesha aham suve pitaramasya murthan mamayoni rapsva antasa mudre tato vitishte bhuvananu vishvotamu dyau varshmano pasprashami aham eva vata iva prava am yarabha mana bhuvanani vishva paro diva para ena prativyaita vati mahina samba bhuva om shanti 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 om atha pradhanika rahasyam Rajo vacha bhagavannavatarame chandikaya svayoditaha etesham prakritim brahman pradhanau vaktum arhasi aradhyayan maya devya svarupayena chadvija vihina bruhi sakalayatha vatpranatasya me rishiru vacha Idam rahasyam paramamana hyeyam prachakshyate bhaktositi na me kinchittava vachyam narahipa sarvasya adhya mahalakshmi striguna parameshwari lakshya lakshya svarupa sa vyapya kritsna uvyavaskita matulingam gadam khetam pana patram cha vikrati Nagarlingam ca yonim ca vikrati nrpamurthani taptakam cana varnabha taptakam cana bhushana chunyam tadakilam svena purayamasa tejasa chunyam tadakilam lokau vilokya parameshwari babhara rupam aparantamasa kevalenahi Sabhinnanjana samkasha damshtranchita varanana Vishalalochana nari babhuvatanu madhyama Khadgapatra shiraketa iralankrta chaturbhuja
kabam hakaram shirasa bhitrana hi shirasrajam tam provachamahalakshmistamasim pramadottamam dadami tava namani yani karmani tani te Mahamaya Mahakali Mahamari Kshudha Trusha Nidra Trushna Chaikavira Kalara Trirduratyaya Imani Tavanamani Pratipadyani Karmakihi Ebih Karmani Te Gnyatva Yodhi Te Soshnute Sukham Tamityuktva Mahalakshmi Svarupama Paranarpa Sattva Kena Tishudhena Gunene Duprakandatau Akshamalan Kushatara Vila Pustakatarini Sabhabhuvavaranari Namanyasya Ichasadadau Mahavidya Mahavani Bharati Vatsaraswati Arya Brahmi Kamadhenur Veda Garbha Sureshwari Adhova Chamahalakshmir Mahakalim Saraswadim Yuvan Janayatan Devyau Mithune Svanurupataka Ityuktva Te Mahalakshmi Sasarja Mithunam Svayam Hiranyagarbhau ruchirau stripumsau kamalasanau Brahman vidhe virincheti dhatarityahatannaram Shri Padme kamale lakshmi tyahamata striyanchatam Mahakali bharati cha mihune srjatasaha Etayorapi rupani namani cha vadami te Nilakantham raktabahum svetam ganchandra shekharam Janayamasa purusham mahakali sitam striyam Sarudra shankarastanu kapardi chatrilochanaka Trai vidya kamadhenu sastri bhasha svarakshara Saraswati striyam gaurim krishnam chapurusham narpa Janayama sanamani tayora pivadamite Vishnu Krishna Hrishikesho Vasudevo Janardana Uma Gauri Sati Chandri Sundari Sukhaga Sukha Eva Yuvataya Sadhya Purushatvam Prapedire Chakshushmantonu Pashyanti Netare Tadvido Janaha Brahmane pradadau patni Mahalakshmi nrpatraim Rudraya Gaurim Varadam Vasudevaya Chashriyam Svaraya Sahasambhuya Vilinchondamaji Janata Vidheda Bhagavan Rudrastar Gaurya Sahavirjavan Andamathye Pradhanadikarya Jatamamunrpa Mahabhutatmakam sarvam jagasthavara jangamam Puposhapalayamasa tallakshmya sahakeshavaha Mahalakshmi revamajarajam sarveshvareshvari Nirakara chasakara saivananakhithanaparta Namantarair nirupyaikshanam nananyena kenachita Om Shri Jagadambarpanamastu Atha vai kritika rahasyam Rishiruvacha Trigunatamasi devi satvikiya payodita Sa sharva chandika durga bhadra bhagavati yate Yoga Nidra Hari Rukta Mahakali Tamoguna Hadukhaitavana Shatayam Dushtavam Bhujasanaha Dasha Bhakta Dasha Bhuja Dasha Padam Janaprabha Vishalaya Rajamana Timshan Lochanamalaya Purat Dashanadam Shtrasa Bhima Rupa Pibhumipa Rupa Saubhagya Kantinam Sa Pratishtha Mahashriyam
Kakrabana gada shula shankha chakka bushun dibert harikhan ka mukham shir shan nischoda krutirandadau esha sa vaishnavi maya mahakali duratyaya aradita vashikurya puja kartuschara charam sarva deva sharire pyo yabit bhutamitta prabha triguna sa mahalakshmi sakshan mahishamartini Shvetananani labuja susveta sanamandala Rakta matya rakta pada rakta jangururunmada Suchitta jagana chitta malyam bharavibushana Chitta nulepana kanti rupa saubhagya shalini Ashtadasha buja puja sa sahasra buja sati Ayuttham yatta bakshante dakshinadakrakramat Akshamala chakamalam vano sikulishangada Chakranti shulam parashu shanko granta chapashakaha Chakti dandash charma chapam panapatam kamanduluhu Alankutabu jame biryayudai kamalasanam Sarvadeva maimisham mahalakshmi mimam nirpa Pujayet sarvalokanam sadevanam prabhupavet Gauri deha samudbhutaya satvaika gunashraya Sakshat Saraswati Prokta Shumpa Surani Barhini Tadauchash Tabujabanam Musalam Shula Chakrabrit Chankanganta Langalan Chankar Mukhauvasutadipa Resha Sampujita Bhakya Sarvajnatam Prayachati Shumpa Matini Devi Shumpa Surani Barhini Ityuktani Svarupani Mutinam Tavapartivam Pasanan jagan matu prittagasani shamaya Mahalakshmi yada puja mahakali saraswati Lakshino tarayo puje prishtato mitunattayam Vininchisvara matye rudro gaurya cha dakshine Mame lakshmya harshi kesha purato devatatayam Ashtadasha puja matye mame cha syadashanana Dakshine shtabuja lakshmi mahatiti samarchayet Ashtadasha buja chesha yada puja naradhipa Ashtanana cha shtabuja dakshino taryostada Kala mrityu cha sampuja usarvarishta prashantaye Yada cha shtabuja puja shumpa sunani barhini Navasya shaktaya puja stada rudra vinayakau Navasya shaktaya puja stada rudra vinayakau Namo Devya Itti Stotrair Mahalakshmin Samarchayet Avataratvaya Chayam Stotramanta Stadashraya Ashtadasha Puja Chaisha Puja Mahishamartini Mahalakshmin Mahakali Saiva Prokta Saraswati Ishwari Punya Papanam Sarvaloka Maheshwari Mahishantakariyena Pujita Sajagat Prabhu Pujaye jagatam datrin chandikam patavatsalam Arkhyati viralankarai khanda pushpai sthatottamai Dupai deepai chanaive dhyai nana paksha samanvitai Rutirakthena balinamam sena suryanupam Pranama chamaniyena chandanena sugantina Sakarpurai chatam bhulai bhakti bhava samanvitai Mama bhage krato devya chinna shirsham mahasuram Pujaye mahishayena praptam sayujamishaya Dakshine puratas simham samagram dharmamishvaram Vahanam pujaye devya dittayena characharam Atakrittan jaliputvas tuvita charitairimaihi Ekena vamadhyamena naikene tayaroriha Charitam tantuna jape japan chittama bapnuyat Stotamantai stuvitema yadivajagadambikam Pradakshina namaskaram kritmamudnikritam jalihi Shamapaye jagatatrim muhur muhuratanditaha Atishlokam cha juhuyat paya santila sarpisha Juhuyat stotamantre vachandikaye shubham havihi Namo namah pradai devim pujayet susamahitaha Pratah pranjvalih prahvah prananaro pirchatmani Suchiram bhavaye devim chandikam tanmayo bhavet
evayya pujaye bhaktya pratyaham parameshwarin bhuktva bhogam yathakamam devi sayuchamapnuyat yona pujayate nityam chandikam bhaktavatsalam vasmikrityasya punyani nidrahet parameshwari tasmat pujaya bhupala sarvalokamaheshwarin yatoktena vithadena chandikam sukhamapsyasi om Shri Jagadambarpanamastu. Aam Atamurti Rahasyam Rashiruvacha Nanda Bhagavati Namaya Pavishyati Nandacha Sastuta Pujita Tyata Vashikurya Chakatrayam Kanakottamakantissa Sukanti Kanakampara Devi Kanaka Varnabha Kanakottama Pushana Kamalam Kushapasha Pchairalam Krachachaturpucha Indira Kamala Lakshmi Sa Shri Rukmam Pujasana Vyarakta Dantika Nama Devi Prokta Maya Nagha Tasya Svarupa Vakshyami Shrunu Sarva Payapaham Raktambara Rakta Varna Rakta Sarvanga Pushana Rakta Yudha Rakta Netra Rakta Kesha Tipishana Rakta Tikshna Nakha Rakta Tashana Rakta Tamshtrika Patinariva Nurakta Devi Paktam Pachechanam Vasudeva Vishalasa Sumeru Yugalastani Dirkau lambavati stulau tavativa manoharau Tarkashavati kantau tau sarvananda payoniti Paktan sampaya ye devi sarvakama dukhaustanau Katka patrancha musalalanka lancha pipartisa Akhyata rakta cha munda devi yogeshwaritica Anaya vyapta makilan chakatstavara chankamam Imayas puchayet kakyasa vyapno chicharacharam Atiteya imannityam rakta tantyava pustavam Tamsa paricare devi patim priyamivankana Shakam parini lavarna nilot palavilojana Gampirana pestrivali vipushita tanudari Sukar kashasa mortunga vrittapina ghanastani Mushtim shili mukhaif purnam kamalam kamalalaya Pushpa pallava muladi palatyam shakasanchayam Kamya nantara sair yuktan kshutrun mrityu charapaham Karmukanchas purat kanti bipparti parameshvari Shakam parishatakshi syat saiva durga prakirtita Shakam parim stuvantyayan chapan sampuchayan naman Akshayam ashnute shikramanna panadi sarvashaha Pima pinila varna sa damushtra dashana pasura Vishala lojana nari vritta pina kanastani Chantraha sancha tamarum shiras patrancha piprati Eka vira kalaratri saivokta kamata stuta Tejo mandala durdharsha pramari chitra kanti prita Chitra pramara sankasha maha mariti giyate Ittita murtayo devya vyakhyata vasutatipa Chakanma chushchandikaya kirtitah kamatenava Itam rasyam paramannava chyanyasya kasya chita Vyakhyanandivya murtina matishvavahitasvayam Devya jananta vakhyatam kuhyat kuhyataram mahat tasmat sarva prayatnena sarva kama palapratam Om Shri Jagadambarpanamastu.
Ata Siddha Kunjika Stotram Om Asya Shri Kunjika Stotra Mantrasya Sadashiva Rishihi Anushtup Chandaha Shri Trigunatmika Devata Aim Bijam Harim Shaktihi Krim Kilakam Mama Sarva Bhishta Siddhyarte Jape Viniyogaha Om Namah Chandikayai Shiva Uvacha Shrudevi Pravakshyami Kunjika Stotramuttamam Yena Mantra Prabhavena Chandi Japa Shubho Bhavet Nakavacham Nargala Stotram Kilakam Narahasyakam Nasuktam Napi Dhyanam Chananyaso Nacharvarchanam Kunjika Pata Matrena Durga Pathapalam Labhet Ati guhyataram devi devanam api durlabham gopaniyam prayatnena svayo nirvaparvati maranam mohanam vashyam stambhano chatanadikam patamatrena samsidhyet kunjika stotramuttamam om aim harim krim chamundayai vichche om glaum hum krim jum sah Jvalaya Jvalaya Jvala Jvala Prajvala Prajvala Aim Hrim Krim Chamundayai Vichche Jvala Ham Sam Lam Ksham Phat Swaha Namaste Rudra Rupinyai Namaste Madhumardini Namah Kaitabaharinyai Namaste Mahishardini Namaste Shumbahantrai Chanishumbha Suraghatini Jagratam Himahadevi Japam Siddham Kurushvame Aim Kari Srishti Rupayai Harim Kari Pratipalika Prim Kari Kapa Rupinyai Bija Rupe Namostute Chamunda Chandakati Chayai Kari Varadayini Vichche Chabhayada Nityam Namaste Mantra Rupini Dham Dhim Dhum Dhurjate Patni Vam Bhim Bhum Vagadhishwari Kram Krim Krum Kalika Devi Sham Shim Shum Me Shubham Kuru Hum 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 Kara Rupinyai Jam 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 Bhanarini Bram Bhrim Bhrum Bhairavi Bhadre Bhavanyai Te Namo Namaha Am Kam Cham Tam Tam Pam Yam Sham Bhim Dhum Aim Bhim Ham Kram Dijagram Dijagram Trotayat Trotaya Deeptam Kuru Kuru Swaha Pam Pim Pum Parvati Purna Kham Khim Khum Khechari Tatha Sam Sim Sum Saptashati Devya Mantra Siddhin Kurushvame Idantu Kunjika Stotram Mantra Jagarti Hetave Avakte Naiva Dattavyam Gopitam Raksha Parvati Yastu Kunjikaya Devihinam Saptashatim Patet Natasya jayate siddhiraranye rodhaneyatha Om Shanti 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 Om Aparadha sahasrani kriyante harnishammaya Daso yamiti mam matva kshamasva parameshwari Avahanan na janami na janami visarjanam Pujan chaiva na janami kshamyatam parameshwari Mantrahinam kriyahinam bhaktihinam sureshwari Yat pujitam maya devi paripurnam tadastume Aparadhashatam kritva jagadambeti chocharet Yangatim samavaproti natam brahmadayasurah Saparadhosmi sharanam praptastvan jagadambike Idani manukampyo hai yathe chesatatha kuru Ajnanat vismrter brantya yanyu namadikam kritam Tat sarvam kshamyatam devi prasida parameshwari Kameshwari jagannata sachidananda vigrahe Grahanarchami mam pritya prasida parameshwari Guhyati guhya goptri tvam grahanasmat kritam japam Siddhir bhavatu me devi tvat prasadat sureshwari Om Shri Jagadambarpanamastu Om
svasti prajabhyah paripalayantam nyayena margena mahim mahishah go brahmanebhyah shubhamastu nityam samasta lokah sukhino bhavantu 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 om shanti shanti shantihi shri gurubhyo namaha harihi om shri sai ishvaraya namaha harihi om